पाण्डुरङ्गाष्टकं महायोगपीठे तटे भीमरत्यावरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् तटिद्वाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं तिष्टकायां समन्यस्तपादम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गं प्रमाणं भवाभ्येरितं मामकानां नितम्बः कराभ्यां धृतो येन तस्मात् विधातुर्वसत्यैः धृतो नाभिकोषः परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्मृत्कौस्थभालङ्कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासम् शिवं शान्तमीढ्यं वरं लोकपालम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गं शरश्चन्द्रबिम्बाननं चारुहासम् रसत्कुण्डलाक्रान्तगण्डस्थलान्तं जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं किरीटोज्ज्वलत्सर्वदिग्भ्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घ्यैः त्रिभङ्गाकृतिं बर्हमाल्यावतं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं विभुं वीणनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेषं दधानं गवाम् वृन्दकानन्ददं चारुहासम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् अजं रुक्मिणीप्राणसञ्जीवनं तं परं धामकैवल्यमेकं तुरीयम् प्रसन्नं प्रपन्नार्तिहरं देवदेवम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्तवं पाण्डुरङ्गस्य वै पुण्यदं ये पठन्त्येकचित्तेन भक्त्या च नित्यं भवाम्भो निं ते वितीर्त्वान्तकाले हरेरालयं शाश्वतं प्राप्नुवन्ति इति श्रीमत्परमंसपरराजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ पाण्डुरङ्गाष्टकं सम्पूर्णम्